अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः। श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिम् यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्थलितराणि तृणाय मेने अस्मद्गुरोः भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। गीतासु गीता कर्तव्या किमन्यैः शास्त्रविस्तरैः या स्वयं पद्मनाभस्य मुखपद्माद्विनिसृता। नमो नमो यामुनाय यामुनाय नमो नमः। नमो नमो यामुनाय यामुनाय नमो नमः। श्रीमद्गीता भाष्ये त्रयोदशः अध्यायः तत्र द्वितीयः श्लोकः तत्रत्य वाक्यार्थघट्टे अनुवर्तनभागः। एकदृष्ट्या तु द्वितीय श्लोकस्य पञ्चमो वर्गः। एवं रूपेण अर्थानुसन्धाने कृते सत्येव एकविज्ञानेन सर्वविज्ञानप्रतिज्ञा या वर्तते सापि उपपन्नतरा भवति इत्यभिहितम्। इदानीं अग्रेपि उपादानोपादेयत्वं जगद्ब्रह्मणोः यत् शास्त्रे अङ्गीकृत्य उपपादितं तदत्र समन्वयपूर्वकं समुपदर्शयति। हन्ताहमिमास्ति स्यो देवता अनेन जीवेन आत्मनानुप्रविश्य नामरूपे व्याकरवाणी इति तिस्रो देवता इति सर्वम् अचिद्वस्तु निर्दिश्य तत्र स्वात्मक जीवानुप्रवेशेन नामरूपव्याकरणवचनात् सर्वे वाचकाश्शब्दाः अचिज्जीवविशिष्टपरमात्मनः एव वाचकाः इति कारणावस्थपरमात्मवाचिना शब्देन कार्यवाचिनशब्दस्य सामानाधिकरण्यं मुख्यवृत्तम्। अतः स्थूलचिदचित्प्रकारं ब्रह्म एव कार्यं कारणञ्च इति ब्रह्मोपादानं जगत्। एतादृशम् अर्थानुसन्धानं क्रियते चेदेव परब्रह्मतत्त्वस्य जगदुपादानत्वम् उपपादयितुं शक्यते इति दर्शयति। परमपुरुषः एव प्रतिज्ञामकरोत् कृत्वा स्वयमेव बहु अभवत्। बहुभवनसङ्कल्पं कृत्वा सर्जनमकरोत्। सृष्टिप्रक्रियायामपि स्वयं वक्ति अनेन जीवेन आत्मना अनुप्रविश्य नामरूपे व्याकरवाणीति। अनेन जीवेन आत्मना अनुप्रवेशः कस्मिन् क्रियते इति चेत् यानि सृष्टानि पञ्चमहाभूतानि तेषु प्रवेशः क्रियते। तेऽपि मयैव सृष्टाः मच्छरीरभूताः एव विस्तारिताः। अतः वक्ति इमास्तिस्यो देवताः हन्त आश्चर्यम्। इमाः तिस्रोः तिस्रो देवताः देवतात्रयम् अधिदैवत्यम् इत्येवं रूपेण उच्यते। एतासु
तीसरोषु इत्यर्थः भूतेषु इत्यर्थः अधिभूतरूपेण विद्यमानत्वात् देवताः एव अत्र उच्यन्ते पृथिवी अधिदेवता जलाधिदेवता एवञ्च तेजोधिदेवता अतः तिसृषु देवतास्वपि अन्तर्यामित्वं परमपुरुषस्य तदपि कथं जीवेन सह देवतास्वपि नाम देवताशरीरेष्वपि अहमेव अन्तर्यामिरूपेण प्रविशामि यद्यपि तस्य तस्य पदार्थस्य अधिदैवत्यम् एकं वर्तते तासु देवतास्वपि प्रवेशः ममैव अहं देवभूतः योऽयं जीवो वर्तते तेन सह तत्र अहं प्रविशामि प्रविश्य तस्य तस्य पदार्थस्य नामव्याकरणं रूपव्याकरणं करवाणि इति प्रतिज्ञां करोति सङ्कल्पपूर्वकं प्रतिज्ञाय सः स्वतः तत्र प्रविश्य नियमनं करोति इति स्पष्टरूपेण श्रुतौ एव छान्दोग्ये उपपादितत्वात् तद्वक्ति अत्र इति तिस्रो देवताः इति सर्वं तत्तदधिदेवात्मकम् अचिद्वस्तु निखिलमपि निर्दिश्य तिस्रो देवताः इति त्रयाणामेव भूतानाम् अधिदेवताः अत्र प्रोक्ताः उपलक्षणविधया पञ्चापि ग्राह्याः उपलक्षणविधया सर्वेऽपि इत्यर्थः नाम सर्वेष्वपि भूतेषु इत्यर्थः सर्वेष्वपि अचिद्वस्तुषु इत्यर्थः सर्वेष्वपि अचिद्वस्तु वस्तुषु स्वात्मकजीवानुप्रवेशः जीवेन सह अहम् अनुप्रवेशं करोमि इति चेत् जीवः प्रविशति तेन सह इति चेत् जीवे एव अहं पूर्वमेव स्थित्वा तेन सह प्रविशामि अतः जीवोऽपि स्वात्मकः परमात्मात्मकः परमात्मात्मकेन जीवेन जीवरूपेण प्रविश्य इत्यर्थः तासु देवतासु तिसृषु भूतेषु इत्यर्थः एव प्रविश्य शब्दः तत् स्पष्टयति अत्र नामरूपव्याप्रवेशेन नामरूपव्याकरणवचनात् अत्र रामरूप इत्यभूत् प्रिण्टिङ्ग् मिस्टेक् नामरूपव्याकरणवचनात् नामव्याकरणं रूपव्याकरणम् इति उभयमपि अहमेव करवाणि इति स्पष्टरूपेण उपपादनात् वचनात् तदानीं किं भवति तत्तद्वाचकः शब्दः यो वर्तते भूतानां वाचकः शब्दः पृथिवी इति शब्दः जलमिति शब्दः एवं वायुरिति शब्दः कं वक्ति इति चेत् तत्तद्वस्तु वक्ति तत्तदधिदेवतां वक्ति तत्तदधिदेवता अन्तर्भूतत्वेन रूपेण विद्यमानं जीवं वक्ति तत्तज्जीवान्तर्यामिकं च तं परमात्मानं च वक्ति मुख्यवृत्त्या तु वृत्तित्वं परमपुरुषस्यैव अतः अन्तर्यामिरूपेण विद्यमानस्य नियामकस्य मुख्यवृत्तस्य यदाधीन्यं एतेषां सर्वेषामपि तादृशस्यैव वाचको भवति सः शब्दः पृथिवीशब्देन पृथिव्यन्तर्यामिरूपेण विद्यमानः परमपुरुषः वाच्यः जलशब्देन जलान्तर्यामिभूतः योऽयं परमपुरुषः मुख्यान्तर्यामिरूपेण विद्यमानः परमपुरुषः स एव वाच्यः इत्येवं रूपेण तत्तद्वाचकाः शब्दाः तमेव उपपादयन्ति अतः तत् स्पष्टयन्ति अत्र परमात्मवाचिना शब्देन कारणावस्थपरमात्मवाचिना शब्देन कार्यवाचिनः शब्दस्य सामानाधिकरण्यं मुख्यवृत्तम् अतः एव सामानाधिकरण्यम् अनेन जीवेन अनुप्रविश्य तत्र नामरूपे व्याकरवाणी इत्येवं रूपेण स्पष्टरूपेण उक्तत्वादेव हेतोः कारणवाचिशब्दः
एवञ्च कार्यवाचि शब्दः इति अनयोः द्वयोः अपि समानाधिकरण्यं समान विभक्तिकत्वं योग्यं भवति अत एव अयमात्मा ब्रह्म अहं ब्रह्मास्मि तत्त्वमसि इत्यादयः शब्दाः अपि समानाधिकरण्येन समान विभक्तिक प्रयोग रूपेण समायान्ति इत्यर्थः इति समानाधिकरण्यं तत् मुख्यवृत्तमेव गौणवृत्तं नास्ति गौण प्रयोगः सर्वथा न भवितुम् अर्हति अपि तु मुख्य प्रयोगः एव तच्छब्दवाच्यः अपि मुख्यः त्वं शब्दवाच्यः अपि मुख्यः भवद्दृष्ट्या तु अद्वैतपद्धत्या तु एकस्य गौणार्थत्वम् अपरस्य मुख्यार्थत्वं वक्तव्यं भवति तदानीं श्रुतौ एव विद्यमानस्य पदद्वयस्य एकस्य मुख्यार्थत्वम् अपरस्य गौणार्थत्वम् इति उपपादनीयं भवति भगवद्वाणीविलासे एकोऽपि शब्दः गौणः भवितुमेव नार्हति सर्वोऽपि मुख्य एव अतः मुख्यवर्तित्वं यदि साधयितुं शक्यते तर्हि गौणवृत्त्याः प्रकल्पनस्य अपेक्षा का अतः गौणवृत्तिप्रकल्पनं मुख्यवृत्तस्य बाधे एव परिकल्पितो भवति मुख्यवृत्तेः बाधे एव अत्र नास्ति अतः गौणवृत्तिप्रसङ्गः एव न सम्भवति तदाधारेण वक्ति अतः स्थूलचिदचित् प्रकारं ब्रह्म एव कार्यं कारणञ्च भवति अत एव अत्र स्थूलचिदचित् प्रकारं ब्रह्म कार्यम् एवं सूक्ष्मचिदचित् प्रकारं ब्रह्म कारणम् इत्यर्थः स्थूलचिदचित् प्रकारं ब्रह्म इत्येवं रूपेण कार्यं जगत् उच्यते सूक्ष्मचिदचित् प्रकारं ब्रह्म कारणम् इत्युच्यते एवञ्च कारणावस्थायामपि ताभ्यां सहैव परमपुरुषः अस्ति कार्यावस्थायामपि ताभ्यां सहैव परमपुरुषः अस्ति तत्रापि कारणावस्थायाम् अन्तर्यामिरूपेण नियामकः अत्रापि कार्यावस्थायाम् अन्तर्यामिरूपेण प्रत्येकस्यापि अयं नियामकः एव अन्तर्यामी एव इत्यर्थः इति अत एव कार्यं कारणञ्च इति ब्रह्म उपादानं भवति इदं जगत् ब्रह्मोपादानं भवति नाम ब्रह्मोपादानं जगत् उपादानं जगत् किमुपादानं ब्रह्मोपादानं जगत् भवति इत्यर्थः परमपुरुष एव स्वयमेव चिरचिदात्मकः बहु भवति अतः स्वकीयविशेषणस्यैव अयं विस्तारः नु नामव्याकरणं रूपव्याकरणञ्च अतः ब्रह्मोपादानं जगत् यथा मृदुपादानं घटः मृदुपादानो घटः तथा ब्रह्मोपादानं जगत् इत्यर्थः इति सूक्ष्म चिदचिद्वस्तुशरीरं ब्रह्मैव कारणम् इति जगतः ब्रह्मोपादानत्वे अपि सङ्घातस्य उपादानत्वेन चिदचिदोः ब्रह्मणः च स्वभाव असङ्करः इति उपपन्नतरः सूक्ष्म चिदचिद्वस्तुशरीरं ब्रह्म ब्रह्मैव कारणं कार्यमपि ब्रह्मैव तत्तु सूक्ष्मावस्थं ब्रह्म अत्र तु स्थूलावस्थं ब्रह्म इत्यर्थः एवञ्च सूक्ष्मचिदचिच्छरीरमेव ब्रह्म कारणावस्थायामपि तदीयं शरीरं किम् इति चेत् चिदचिदेव परन्तु सूक्ष्मरूपेण भवति कार्यावस्थायां कार्यं किम् इति चेत् विस्ताररूपम् इदं विस्तृतरूपम् इदं जगत् जगदपि किं तस्यैव विस्तारः तस्य शरीरस्यैव विस्तारः तस्य अचिदात्मकस्य शरीरस्य विस्तारः स्वरूपविस्तारः तस्यैव चिदात्मकस्य जीवस्य सूक्ष्मरूपस्य तस्य धर्मभूतज्ञानद्वारा स्वभावेन विस्तारः सः एव चिद्विस्तारः एवं चिदचिदात्मकस्य अस्य प्रपञ्चस्य विस्तारः एवं रूपेण अस्माभिः आलोक्यते अतः ब्रह्मैव कारणं कीदृशं सूक्ष्मचिदचिद्वस्तुशरीरं ब्रह्मैव कारणं जगतः ब्रह्मोपादानत्वेऽपि एवं रूपेण जगतः
ब्रह्म उपादानत्वं सिद्धं भवति साधितं भवति नाम कारणं ब्रह्म इत्याकारकं उपपादितं भवति तदपि उपादान कारणं ब्रह्म इति उपपादितं भवति निमित्त कारणमिति न संकल्पं कृत्वा सृजति इत्याकारकं केवलं निमित्त कारणत्वं नास्ति तादृश संकल्पस्तु अस्त्येव अतः निमित्त कारणत्वोपि अस्ति तेन सह उपादान कारणत्वमपि स्वस्यैव स्वशरीरद्वारा अतः ब्रह्मोपादानत्वं जगतः सिद्धं भवति इत्यर्थः एतादृश उपादानत्वे अपि संघातस्य उपादानत्वेन संघातस्य विशिष्टस्य इत्यर्थः कस्य चिदचित् विशिष्टस्य परमपुरुषस्य नाम चिदचित् ईश्वररूपेण विद्यमानस्य सूक्ष्मस्यैव तस्य कारणत्वेन ब्रह्मणः स्वभाव असंकार्यं असंकरः इत्यर्थः उपादानत्वेन चिदचिदोः ब्रह्मणश्च स्वभाव असंकरः अपि उपपन्नतरः भवति यदि संघातस्यैव कारणत्वम् इत्युच्यते तदानीं तस्य स्वभावेपि सांकर्यं न भवति कस्य चित् स्वभावस्य अचित् स्वभावे सांकर्यं नास्ति अचित् स्वभावस्य चिति सांकर्यं नास्ति चिदचिदोः ईश्वरे परमपुरुषे परब्रह्मणि अपि सांकर्यं नास्ति इत्यतः चिदचिदात्मकस्य अस्य परब्रह्मतत्त्वस्य संघातरूपस्यैव कारणत्वं जगत्कारणत्वं स्थूलचिदचिद्विशिष्टब्रह्मकारणत्वम् इत्येवं रूपेण उपपादनात् त्रयाणां स्वभावसाङ्कर्यमपि न भवति उपपन्नतरं भवति परिरक्षितं भवति इत्यर्थः इति कथं परिरक्षितं भवति इति चेत् जीवः विस्तारं प्राप्नोति स्वभावेन अचेतनं विस्तारं प्राप्नोति स्वरूपेण अनेन चिद्विस्तारः जीवे भवति अचिद्विस्तारः अचेतने भवति प्रकृतौ भवति प्रधाने भवति परं ब्रह्म तु निर्विकारमेव तिष्ठति तस्य तु स्वभावे वा स्वरूपे वा विकारे एव न भवति तत्तु ज्ञानघनरूपमेव तत् स्वप्रकाशम् एवमेव अवतिष्ठते एवञ्च कार्यमपि सिद्धं तस्य स्वभावे अपि दोषस्य प्रसक्तिः न भवति निर्लिप्तमिव तत् अवतिष्ठते सङ्कल्पकारकरूपेण तत् साक्षिरूपेण अवतिष्ठते अतः तत्र स्वभावसाङ्कर्यस्य प्रसक्तिः अपि न भवति तत् कथं तदपि उपपादयति यथा शुक्लकृष्णरक्ततन्तुसङ्घातोपादानत्वेऽपि चित्रपटस्य तत्तत्तन्तुप्रदेशे एव शौक्ल्यादिसंयोगः इति कार्यावस्थायामपि न सर्वत्र वर्णसङ्करः कारणवशात् सर्वत्र च असङ्करः तथा चितचिदीश्वरसङ्घो सङ्घात उपादानत्वे अपि जगतः कार्यावस्थायामपि भोक्तृत्वभोग्यत्वनियन्तृत्वनियाम्यत्वादि असङ्करः एकम् उदाहरणमुपादाय तदाधारेण परं ब्रह्मतत्त्वस्य कार्यावस्थायाम् असाङ्कर्यम् उपपादयति चित् ईश्वरः चित् जीवः अचित् अचेतनं प्रकृतिः एवञ्च ईश्वरः स्वप्रकाशः तत्र चेतनः भोक्ता एवञ्च अचेतना प्रकृतिः भोग्यभूता भवति अयञ्च ईश्वरः नियन्ता भवति यदि सूक्ष्मसङ्घातेन
स्थूल संघातस्य उत्पत्ति ही उत्पत्तिरपि परम ब्रह्म तत्वस्य तर्हि कस्य भोग्यत्वं कस्य नियंत्रित्वं कस्य भोक्तृत्वं इति निर्णय एव न भवति। भोक्ता भी भोग्यं भवेत् भोग्यमपि भोक्ता भवेत् भोक्ता भोग्यं वा नियंता भी भवेत् इति खलु सिद्धं भवति इति आक्षेप्तुः आशयः। तत् समाधानमत्र उपपादयति दृष्टान्तेन सूक्ष्म चिदचित् विशिष्टं ब्रह्म संघातरूपमेव स्थूल चिदचित् विशिष्टं ब्रह्म कार्यरूपं जगत् सृजति एवं अंगीकारात् संघातस्यैव कारणत्वं उपपाद्यते चेदपि सांकर्यं न भवति। विशिष्टम् इति कथनेन कैर्विशिष्टं त्रिभिः विशिष्टं त्रयाणां वैशिष्ट्यम् अथवा द्वाभ्यां विशिष्टं एकम् इति वा उच्यते। तर्हि द्वाभ्यां विशिष्टं एकं कारणं भवति इत्युक्त्या संघातेन सृष्टिः भवति चेत् संघातस्य तस्य त्रयस्य सांकर्यं परस्परं न भवति। कथम इति चेत् चित्रपटस्य सृष्टिर्भवति। चित्रपटे किं भवति? विभिन्नाः वर्णाः भवन्ति। विभिन्नाः वर्णाः अपि अव्यवस्थितरूपेण न भवति, व्यवस्थितरूपेण भवति। व्यवस्थितरूपेण भवति अत एव विचित्रस्य वर्णात्मकस्य चित्रस्य निर्माणं वस्त्रे भवति, अन्यथा अस्तव्यस्तं भवेत्। एवं नास्ति, कमलपुष्पमेकत्र सृष्टं भवति, अपरत्र एतत् कोमलपुष्पं सृष्टं भवति, अपरत्र मल्लिकापुष्पमिव चित्रं सृष्टं भवति, वस्त्रे एव। विविधवर्णसंयोगेन विचित्राणां भिन्नानां पुष्पाणां सृष्टिर्भवति। अनेन वयं वदामः अयं चित्रपटः इति। तर्हि चित्रपटनिर्माणं कथं भवति इति चेत् विभिन्नवर्णविशिष्टतन्तुभ्यः एव भवति। विभिन्नवर्णविशिष्टाः तन्तवः अपि क्रमेण योग्य आया आच्छादनेन ओतप्रोततां प्राप्नुवन्ति चेदेव चित्रवर्णसृष्टिः भवति। अन्यथा कदाचित् चित्राणां एतेषां समये सम्मेलनेपि एकस्यैव एकस्य कृष्णस्य वर्णस्य वा सृष्टिर्भवेत्। एवं न भवति, विभिन्नवर्णाः अन्यान्यस्थले भवति चेदेव चित्रपटः भवति। तदानीं तत्तद्वर्णसमायुक्ततन्तुः तत्तद्देशे समावेशं प्राप्नोति, तेन चित्रपटनिर्माणो भवति, तेन वर्णानां साङ्कर्यं नास्ति। अत्र श्वेतम्, अत्र शौक्ल्य, अत्र पीतम्, अत्र रक्तम्, अत्र श्यामम् इत्येवं रूपेण भिन्नभिन्नवर्णाः तत्र स्थाने एव समायान्ति, तदपि विभिन्नवर्णविशिष्टतन्तुभ्यः एव। तदानीं यथा एतेषां विभिन्नवर्णविशिष्टानां भिन्नभिन्नस्थाने समावेशेन असाङ्कर्येण चित्रपटस्य सृष्टिः भवति, तथा विभिन्नकार्ययोजनावैशिष्ट्यं यद्वर्तते तदाधारेण चित्रस्य विचित्रस्य प्रपञ्चस्य एकस्य कार्यस्य सृष्टिः भवति। अतः असाङ्कर्यं नास्ति। तत्र पङ्क्तिं पश्यन्तु, शुक्लकृष्णरक्ततन्तुसङ्घात उपादानत्वे शुक्लकृष्णरक्ततन्तु भिन्नभिन्नतन्तु तेषां सङ्घातः
तेनैव पटसृष्टिः तन्तूनाम् उपादानकारणत्वेन पटसृष्टिः समवायिकारणत्वं नैयायिकभाषायाम् उच्यते चेत् तादृशकारणत्वेन चित्रपटस्य सृष्टिः भवति. तत्तत्तन्तुप्रदेशे सहसः तन्तुः एव भवति, तत्र साङ्कर्यं नास्ति. शौक्ल्यादिसंयोगः तत्तत्तन्तुप्रदेशे एव भवति. अतः कार्यावस्थायामपि सर्वत्र सर्वे वर्णाः इति न भवति. चित्रपटः इति चेत् सर्वत्र सर्वे वर्णाः भवेयुः इति न, भिन्नभिन्नस्थाने भिन्नभिन्नवर्णाः. सर्वत्र सर्वे वर्णाः भवन्ति चेत् कदाचित् एकस्य कृष्णस्य पटस्य सृष्टिरेव भवति. अतः तं चित्रपटसृष्टिरेव न भवति तदानीम्. अतः एतत् स्पष्टयति यत् यत् शौक्ल्यादिसंयोगः तत्तत्तन्तुप्रदेशे एव भवति इति, कार्यावस्थायामपि न सर्वत्र वर्णसङ्करः. सर्वत्रापि वर्णसङ्करः नास्ति, कारणवत् सर्वत्र च असङ्करः. यथा कारणावस्थायां भिन्नभिन्नतन्तवः, तथा कार्यावस्थायामपि भिन्नभिन्नस्थाने एव भिन्नभिन्नवर्णाः भूत्वा चित्रपटसृष्टिः भवति. एवम् अत्र चेतनः अत्र अचेतनः इति भूत्वा एव अत्र ईश्वरः इत्यपि स्थित्वा एव अस्य विचित्रस्थिरत्रसरूपस्य प्रपञ्चस्य सृष्टिः भवति. तेन अत्रैव नियाम्यः, अत्रैव नियामकः, अत्रैव नियन्ता इति तु नियमः एव भवति. नियन्ता सर्वथा चिदचिदोः अन्तर्यामिरूपेण साक्षिरूपेण निर्विकाररूपेण ज्ञानस्वरूपेण शुद्धरूपेण शुद्धसत्त्वमयरूपेण अवतिष्ठते. चित्तत्वम् ईश्वरतत्त्वम्, चित्तत्वं चेतनतत्त्वं, तस्य च स्वभावे विकारो भवति, अतः विस्तारं प्राप्नोति. अचित्तत्वं प्रकृतितत्त्वं प्रधानतत्त्वं, तस्य स्वरूपे एव विकारो भवति, अतः बाल्ययौवनसुषुप्त्याद्यवस्थाविशेषादिकं भवति. घटपटादिरूपेण भिन्नभिन्न अवस्थादिकं भवति. शरावभित्यादिरूपेण अवस्थादिकं यथा तथा. अतः स्पष्टयति अत्र कार्यावस्थायामपि भोक्तृत्वभोग्यत्वनियन्तृत्वनियाम्यत्वादिकं यद्वर्तते तत् तस्मिन् असङ्करः एव अवतिष्ठते. नियाम्यः नियामको न भवति, नियाम्यः नियामको न भवति, नियामकः न हि कदापि भोग्यो भवति, भोग्यः न हि कदापि भोक्तापि भवति इत्यर्थः इति. अतः तत्र असाङ्कर्यमेव इत्यर्थः. स्वभाव असङ्करः एव तत्तद्वस्तुस्वभावे चेतनाचेतन ईश्वरेषु स्वभाव असाङ्कर्यमेव इत्यर्थः. तन्तूनां पृथक्स्थितियोग्यानामेव पुरुषेच्छया कदाचित् संहतानां कारणत्वं कार्यत्वञ्च. तत्रापि किमस्ति, तन्तुभ्यः एव कार्यः पटः उत्पद्यते. तन्तुभ्यः कार्यः पटः चेतनाधीनः एव उत्पद्यते. अहं यत्र यस्मिन् स्थाने एषः तन्तुः भवेत् इति योजनां करोमि, तदाधारेणैव तत्स्थाने एव खलु सः तन्तुविशेषः अवस्थितो भवति. तदाधारेणैव खलु तत्रत्यं वर्णम् अस्मत्कृते साक्षात्कारयति, साक्षात्कृतं भवति. अतः तन्तुयोजना वर्णयोजनाधारेण एषः यः कर्ता वर्तते कुविन्दः स एव खलु नियोजयति. एवमत्रापि परमपुरुषः एव कुविन्दस्थानेऽपि विद्यमानः परं ब्रह्म.
तदेव उपादानम तदेव निमित्तमत्र अत्र तु कुविन्दः निमित्त कारणभूतः तंतुः उपादान कारणभूतः। अतः स्पष्टयति तंतूनां पृथक् स्थिति योग्यानां पृथक् स्थातुं योग्याः तंतवः कस्मात् कार्यात् पटात् पृथक् स्थिति योग्यानां पुरुषस्य इच्छया कदाचित् संहतानां कारणत्वं कार्यत्वं च। यदि तंतवः पृथगवस्थितः तदानीं कारणत्वं, तंतवः यदि ओतप्रोतरूपेण अवस्थापिताः तदानीं कार्यत्वं। किमिच्छया? पुरुषेच्छया एव। यदा च एषः तन्तुम् इतः निष्कासयति तदानीं कारणावस्थायाम् अवस्थितिः। नाम पटकर्तनं करोति चेत् भिन्नं भवति खलु, छिन्नं भवति। अतः पुरुषेच्छया एव कार्यत्वं कारणत्वञ्च इह तु चिदचिदोः सर्वावस्थयोः परमपुरुषशरीरत्वेन तत्र तु पुरुषेच्छया कारणत्वम्, अत्र ईश्वरेच्छया कारणत्वं कार्यत्वञ्च। किमर्थम् इति चेत् परमपुरुषः एव चिरचिदोः सर्वावस्थयोः अपि शरीररूपेण विद्यमानः। सर्वावस्थयोः चिरचिदोः परमपुरुषशरीरत्वेन, चिरचिदोः परमपुरुषशरीरत्वात् शरीरी तत्र परमपुरुषः एव। तत्प्रकारतया एव पदार्थत्वात् यदा च परमपुरुषस्य प्रकारत्वं तदानीमेव एतेषां पदार्थत्वम्। परमपुरुषशरीरत्वमस्ति, परमपुरुषः यदि अन्तर्यामिरूपेण भवति परमपुरुषस्य कृते इमे यदा शरीररूपाः भवन्ति तदानीमेव एतेषां पदार्थत्वम्, अन्यथा पदार्थत्वमेव नास्ति। वस्तूनां वस्तुत्वमपि परमपुरुषस्य अन्तर्यामिरूपेण प्रवेशः यदा भवति तदानीमेव सिद्ध्यति इति स्पष्टम् उपपादनं। तदानीमेव पदार्थत्वात् तत्प्रकारः यत् परमपुरुषः एव कारणम्, परमपुरुषः एव कारणं कार्यञ्च स एव यत् कारणावस्थायामपि तत्प्रकारः परमपुरुषः एव अवतिष्ठते, कार्यावस्थायामपि तत्प्रकारः परमपुरुषः एव अवतिष्ठते। अतः कार्यं कारणञ्च तदेव, तस्यैव मुख्यवृत्तत्वम्। अतः सर्वदापि कारणावस्थायां कार्यावस्थायामपि तत्तच्छब्दैः वाच्यः स एव। कारणावस्थायां तन्तुशब्देनापि तन्त्वन्तर्यामिकः परमपुरुषः एव उच्यते, कार्यावस्थायां पटशब्देन पटान्तर्यामिकः परमपुरुषः एव उच्यते। यद्यपि तत्र त्रयः वर्तन्ते, पटः पटान्तर्वर्ति अधिदेवता जीवः, तदन्तर्वर्ति परमपुरुषः। यद् अतः एतेषां त्रयाणामेव पटशब्देन उपपादनम्। अव्युत्पन्नाः अश्रुतवेदान्ताः पटशब्देन केवलम् एतद्वस्तुविशेषं जानन्ति। व्युत्पन्नाः श्रुतवेदान्ताः एतस्मिन् पटे जीवस्यापि अन्तर्यामित्वं, जीव अचेतनपदार्थयोः परमपुरुषान्तर्यामित्वञ्च अवगत्य एतेषां त्रयाणामेव वाचकः अयं शब्दः, तत्रापि मुख्यरूपेण परमपुरुषस्यैव अयं वाचकः पटशब्दः इत्यवजानाति। अतः वेदान्त अध्ययनेन एव व्युत्पत्तिः पूर्णा भवति, अन्यथा वेदान्त अध्ययनं नास्ति चेत् व्युत्पत्तिः अपूर्णा। अमरकोशादिकं पठितं चेदपि तत्तच्छब्दैः केवलं तत्तत् पदार्थाः एव अवगताः, वेदान्तश्रवणेन तत्तत्पदार्थे अनेन जीवेन आत्मना अनुप्रविश्य नामरूपे व्याकरवाणी इत्येवं रूपेण परमपुरुषस्य प्रतिज्ञायाः
स्पष्ट अवगति ही यदा भवति तदानीमेव एषः अवगन्तुं प्रभवति यत् सः शब्दः नहि एतस्य अचेतनस्य वाचकः नवा एतदन्तर्यामि जीवस्य वाचकः नापि च तत्तदधिदेवतायाः वाचकः अपि तु एतत् सर्वान्तर्यामिरूपेण विद्यमानस्य परमपुरुषस्यैव वाचकः इति अवगच्छति इति यावत्पर्यन्तं दामोदरावगतिर्न भवति तावत्पर्यन्तं नारिकेलफलस्य तदुपरि विद्यमानत्वक्पर्यन्तबोधः एव भवति अन्यथा वेदान्त अवगमने तत्तत्पदार्थेन पदेन तत्तदन्तर्यामिकं परमपुरुषमेव अवगच्छति इत्यर्थः घर्मा घर् एमा घर् एमा बेठा दामोदर इति दामोदरावगतिः एव अन्तर्यामि ब्राह्मणम् तन्तूनाम् अतः तदेव अत्र उपपादयति इह तु चिदचिदोः यथा शुक्लकृष्णरक्ततन्तुसङ्घात उपादानत्वेन उपादानत्वेपि चिदचित्रपटस्य तत्तत्तन्तुप्रवेशे एव शौक्ल्यादिसंयोगः इति कार्यावस्थायामपि न सर्वत्र वर्णसङ्करः कारणवत् सर्वत्र च असङ्करः इति असङ्कार्यम् उपपाद्य तन्तूनां पृथक्स्थितियोग्यानाम् एव पुरुषेच्छया कदाचित् सम्मतानां कारणत्वं कार्यत्वञ्च इति चिदचिदोः सर्वावस्थयोः परमपुरुषशरीरत्वेन कारणावस्थायां कार्यावस्थायामपि परमपुरुषशरीरत्वेन तत्प्रकारतया एव पदार्थत्वं परमपुरुषशरीरत्वम् इत्येवं रूपेण अङ्गीक्रियते चेदेव तस्य पदार्थत्वं परमपुरुषप्रकारता यदि वर्तते अस्य जगतः तदानीमेव अस्य जगतः पदार्थत्वं जगति विद्यमानस्य प्रत्येकस्यापि पदार्थत्वम् अतः तत्प्रकारः परमपुरुषः एव कारणं कार्यञ्च स एव कारणावस्थायां कार्यावस्थायामपि तत्तच्छब्दवाच्यः कारणावस्थाय कारणावस्थायां तन्तुशब्दवाच्यः कार्यावस्थायां पटशब्दवाच्यः कारणावस्थायां मृत्तिकाशब्दवाच्यः कार्यावस्थायां घटशब्दवाच्यः कारणावस्थायां पितृशब्दवाच्यः कार्यावस्थायां पुत्रशब्दवाच्यः अपि स एव इत्यर्थः इति अतः इति विशेषः स्वभावभेदः तदसङ्करः च तत्र अत्र च तुल्यः अतः स्वभावभेदः अपि तेषां त्रयाणां भिन्नभिन्नरूपेणैव भवति तेषां स्वभावानां साङ्कर्यमपि न भवति इत्यर्थः स्वभावोऽपि रक्षितः असाङ्कर्यमपि अनेन परिरक्षितं भवति इत्यर्थः तत् उभयत्रापि तुल्यः समानः कारणावस्थायां कार्यावस्थायामपि इत्यर्थः एवञ्च सति परस्य ब्रह्मणः कार्यानुप्रवेशे अपि स्वरूपान्यथाभावात् अविकृतत्वम् उपपन्नतरम् इति अग्रे पुनः तत्र विकाराभावः कीदृशः इति तदपि वक्ति वस्तुतः अनेनैव प्रोक्तं भवति तत् तथा च इत्यनेन सिद्धान्तितं भवति इति उपपादयति तत् कथमिति अग्रिमे वर्गे आलोकयामः यतोहि समयः अतीतः भवद्भिः विलम्बेन वर्गे आगमनं कृतम् अतः अस्तु गीतासु गीता कर्तव्या किमन्यैः शास्त्रसञ्चयैः या स्वयं पद्मनाभस्य मुखपद्माद्विनिःसृता